ओम अस्मत् गुरु भयं नमः रक्षेयिनार्जमारम् भाम नार्या मनमजमाम अस्मदाचार्य पर्यंतम् वंदे बुद्धपरं परं असुदेवसुतं देवं कम्सचानुरमदनुं देवके परमानं दुम कृष्णं वंदेजगं गुरुं अधस्री विष्णुः अष्टोत्रसेतनामस्तोत्रम् अष्टोत्रसेतम् नामन् विष्णोर्तुलते स्य श्रवण मात्रेण नारायणो नारा भवेत कृष्णर् जयस्नल वश वश करो देवदेवो ऋषकपि दामोदर दीनबन्धो राजदेवो दितेसुतः परमात्मा परात्परः नगधारि च विश्वात्मा कृष्णः कलिमालापः कौसवोध्वासितोरस्को नरनारायणो हरिः हरो हरि हर प्रियः स्वामी वैकुण्ठो विस्वतोमुखः ऋषिकेशवप्रमेयात्मा वराहो धरणीधरः धर्मेशो धरणीनादोऽध्ययो धर्मभृतां वरः सहस्रशेषपुरुषः सहस्राक्षसहस्रपात् गसर्व सरण्य साधुवल्ल कौसल्यांदन श्रीमा कुनाशकर्ता जगद्भर्ता जगद्धर्ता जगज्जेता जना जानकी वल्लभो देवो जय रो जयेश क्षीराब्दिवासी क्षीरादीतनया वल्लभ शेषसायी पर्णगारिवाहनो विष्टरश्रवः माधवो मधुरानाधो मुकुन्दो मोहनासनः धैचारिः पुण्डरीकाशोऽस्यतोः मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयो शुद्धो ललदेवो जगत्प्रभुः ऐग्रीवो जितिरिभुः रूपेन्द्रोरुक्णीपतिः सर्वदेवमयः श्रीसर्वाधाराः सनातनः सौम्यः सौम्यप्रदः स्रष्टविश्वस्य नो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिराघवो मधुसूदनः नितिशिकदितं त्वां दिव्यनाम्नमष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमित दुःखधारिद्रदुर्भाग्यनाशनं सुखवर्धनं सर्वसंवत्करं सौम्यो महापातकनाशनं पातुरुद्राय प्रेन्द्र प्रेन्द्रपटदेकाग्रमान् तस्य वि नश्यन्ति विपदा रासेहसिद्धिमाप्नया इति श्रीविष्णु अष्टोत्तरस्य तु नामस्तोत्रं सम्पूर्ण ॐ अस्मद्गुरुभ्यों नमः